नमस्सर्वेभ्यः। भाषापाकः द्वितीयः इत्यस्य अद्य 22 पाठः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अस्माकं विषयाणाम् आवल्यां विद्यमानः अग्रिमः विषयः संख्याः इति। अस्य अध्ययनम् अद्य कुर्मः। लघुविषयः तत्र त्रयः एव लेखाः सन्ति। प्रारभामहे। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः पञ्चचत्वारिंशदधिकशततमः पाठः संख्यालेखनस्य विषये सूत्राणां केषाञ्चन प्रतिपादनं करोति। सो संख्याः कथं लेखनीयाः? हाउ डू यू राइट 89, हाउ डू यू राइट 73, हाउ डू यू राइट 48? प्रायेण सर्वैः ज्ञायते। प्रवेश परिचय लेवल एवरीबडी नोज हाउ टू राइट नंबर्स। तत्र कानि सूत्राणि विद्यन्ते तस्मिन् विषये कानिचन एव सूत्राणि अत्र उक्तानि सन्ति। सर्वाणि सूत्राणि न सन्ति। विशिष्टानि कानिचन त्रीणि एव सूत्राणि अत्र अस्माभिः पठितव्यानि। तत्र वस्तुतः केवलं त्रीणि सूत्राणि अष्टाध्याय्यां क्रमेण एव विद्यन्ते। तेषामेव अध्ययनम् अत्र आवश्यकम्। 6347 द्व्यष्टनः संख्यायाम् बहुव्रीह्यशीत्योः त्रेस्त्रयः तथा च विभाषा चत्वारिंशत् प्रभृतौ सर्वेषाम् इति त्रयाणामेव सूत्राणाम् अध्ययनम् अत्र इष्यते। तत्र पश्यामः प्रथमं सूत्रं द्व्यष्टनः संख्यायाम् अबहुव्रीह्यशीत्योः इति सूत्रेण किमुच्यते इति चेत् संख्यावाचके शब्दे यदि द्वि इति शब्दः नो चेत् अष्टन् इति शब्दः पूर्वपदरूपेण विद्यते, तथा च कश्चन अन्यः संख्यावाचकः शब्दः उत्तरपदरूपेण विद्यते। सो बेसिकली व्हेन यू आर क्रिएटिंग अ नंबर लाइक से 12 द्वादश, सो द्वि इति पूर्वपदरूपेण विद्यते, दश इति उत्तरपदरूपेण विद्यते। तत्र पूर्वपदस्य आकारादेशः भवति। सो द्वि इति शब्दस्य संख्यावाचके शब्दे पूर्वपदरूपेण विद्यमानस्य द्वि इति शब्दस्य आकारादेशः भवति। सो द्वि प्लस दश becomes द्वादश and not द्विदश. Same way 22 द्वि प्लस विंशतिः becomes द्वाविंशतिः and not द्विविंशतिः. Same द्वि प्लस त्रिंशत् becomes द्वात्रिंशत्. अतः अत्र द्वादश द्वाविंशतिः द्वात्रिंशत् त्रिषु अपि उदाहरणेषु द्वि इत्यस्य द्वा इति आदेशः भवति, आकारादेशः भवति। तस्य इदं सूत्रम्। अनेनैव प्रकारेण अष्टन् शब्दस्य विषये अपि अष्टन् प्लस दश नकारस्य आकारादेशः अष्टादश। एवमेव अष्टाविंशतिः अष्टात्रिंशत् इति अत्र उदाहरणानि। द्वितीयं सूत्रं त्रेः त्रयः। सरलं सूत्रम् अस्याम् आवल्याम् अग्रे एव विद्यते। त्रेः त्रयः सः एव सन्दर्भः। त्रि इति शब्दस्य त्रयस् इति आदेशः भवति। त्रेस्त्रयः इति सूत्रं। त्रि प्लस दश त्रि इत्यस्य त्रयस् आदेशः अग्रे सन्धिकार्यं भवति त्रयोदश। त्रि प्लस विंशतिः त्रयस् प्लस विंशतिः, टाइपिंग मिस्टेक, त्रयस् प्लस विंशतिः त्रयोविंशतिः। त्रि प्लस त्रिंशत् त्रयस् प्लस त्रिंशत् त्रयस्त्रिंशत्। अनेन प्रकारेण अत्र द्वि शब्दस्य आकारादेशः, अष्टन् शब्दस्य आकारादेशः, त्रि शब्दस्य त्रयस् आदेशः संख्यानिर्माणेषु एतयोः सूत्रयोः सिद्ध्यति इति आशयः। तत्र सूत्रे एव कश्चन अपवादः अपि अस्ति। अन्ते किं लिख्यते? अशीत्योः। अशीति इति शब्दः उत्तरपदरूपेण अस्ति चेत् एतत् कार्यं न करणीयम्। अतः अशीति इति उत्तरपदस्य विषये आकारादेशः नो चेत् त्रयस् इति आदेशः न भवति।
सो द्वि प्लस अशीतिः तत्र द्वा प्लस अशीतिः इति न भवति, केवलं यणादेशं कृत्वा द्व्यशीतिः। एवमेव 3 प्लस अशीतिः तत्र त्रयस् इति न भवति, त्र्यशीतिः। सो शी मस्ट बी दीर्घ ओवर हियर। अष्टन् प्लस अशीतिः न लोपः प्रातिपदिकान्तस्य इति नकारलोपः, अष्ट प्लस अशीतिः सवर्णदीर्घं कृत्वा अष्टाशीतिः। अनेन प्रकारेण यत्र संख्यानिर्माणे पूर्वपदरूपेण द्वि इति विद्यते, अष्टन् इति विद्यते, तत्र तयोः आकारादेशः, परन्तु यत्र अशीति इति शब्दः विद्यते तत्र तस्य निषेधः कृतः अस्ति। अस्माभिः इदानीं केवलं 30 इति यावदेव उदाहरणानि दृष्टानि। अग्रे किं भवति इति चेत् तस्य कृते तत्र विद्यमानं तृतीयं सूत्रं विभाषा चत्वारिंशत् प्रभृतौ सर्वेषाम्। सो 40 इत्यस्मात् ऑनवर्ड्स सः आदेशः विकल्पेन भवति। अतः चत्वारिंशत् इत्यतः अग्रे अयम् आकारादेशः विकल्पेन भवति। सेम् वे त्रयस् इति आदेशः अपि विकल्पेन भवति। तत्र एकं वार्तिकम् अपि पाठ्यते, प्राक्शतात् इति वक्तव्यम्। सो फ्रॉम 40 टिल 100 दिस रूल हैज टू बी फॉलोड। अतः किं वदामः, 10 इति उत्तरपदरूपेण अस्ति चेत् नित्यम् आदेशः, 20 इति उत्तरपदरूपेण अस्ति चेत् नित्यम् आदेशः, 30 इति उत्तरपदरूपेण अस्ति चेत् नित्यम् आदेशः, 40, 50, 60, 70 एतत् सर्वम् उत्तरपदरूपेण अस्ति चेत् विकल्पेन आदेशः, 80 इति उत्तरपदरूपेण अस्ति चेत् नैव भवति आदेशः, 90 इति उत्तरपदरूपेण अस्ति चेत् विकल्पेन आदेशः, 100 इत्यस्मात् अनन्तरं नैव भवति आदेशः। So all that has been captured over here. द्विचत्वारिंशत् नो चेत् द्वाचत्वारिंशत्. So चत्वारिंशत् इत्यस्य विषये विकल्पेन आदेशः. You can go through this table on your own. 50 इत्यस्य विषये विकल्पेन, 60, 70 इत्यस्य विषये विकल्पेन. For अशीति we had a निषेध on the previous slide, अतः तस्य उदाहरणं नास्ति. 90 इत्यस्य विषये विकल्पेन, 100 इत्यस्मात् अनन्तरम् आदेशः न भवति। प्राक्शतात् इति वक्तव्यम् इति तत्र वार्तिकम्। अतः अयमेव विषयः अत्र अस्मिन् पाठे चर्चितः अस्ति, किमपि अन्यत् न विद्यते। तत्र द्वि इत्यस्य द्वा, त्रि इत्यस्य त्रयस्, अष्टन् इत्यस्य अष्टा इति आदेशः संख्यानिर्माणे, वी आर ओन्ली टॉकिंग अबाउट द नंबर्स, संख्यानिर्माणे कुत्र नित्यं भवति, कुत्र विकल्पेन भवति, कुत्र न भवति इत्येव सर्वं चर्चितमस्ति। So all these numbers are by hearted, memorized by all of us. अत्र तेषां प्रक्रिया कथं सिद्ध्यति, कीदृशः आदेशः भवति, एतदेव अत्र अस्मिन् पाठे निर्दिष्टं वर्तते। अत्रैव भवतां पुस्तके विद्यमानस्य 45अधिकशततमस्य पाठस्य अध्ययनं समाप्तम्। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 46अधिकशततमः पाठः सर्वेषां संख्याशब्दानां कानि प्रातिपदिकानि इत्यस्मिन् विषये आदौ किञ्चित् विवृणोति। So again we have a table over here. This again should be trivial for all of you. एक इत्यस्य प्रातिपदिकम् एक, सो द्वौ इत्यस्य प्रातिपदिकं द्वि, त्रयः इत्यस्य प्रातिपदिकं त्रि, चत्वारः इत्यस्य प्रातिपदिकं चतुर्, पञ्च इत्यस्य प्रातिपदिकं पञ्चन्, षट् इत्यस्य प्रातिपदिकं षष्, सप्त अष्ट इत्यस्मात् अग्रे नवदश यावत् तत्र नकारान्तानि प्रातिपदिकानि। एतानि सर्वाणि प्रातिपदिकानि तेषाम् अन्तिमः वर्णः, केषु लिङ्गेषु तेषां प्रयोगः भवति, केषु वचनेषु तेषां प्रयोगः भवति इति सर्वम् अत्र निर्दिष्टम् अस्ति। सो दिस् इस् टिल् 19। 20, 30, 40 इत्येतेषां विषये नेक्स्ट कॉलम मध्ये निर्दिष्टम् अस्ति। तत्र 20 इत्यस्मात् आरभ्य नित्यम् एकवचने एव भवति। 20, 30, 40, 50 इत्यस्मात् यावत् 90 इति पर्यन्तं सर्वेपि शब्दाः स्त्रीलिङ्गे प्रयुज्यन्ते। 100 इत्यस्मात् आरभ्य पुल्लिङ्गे नपुंसकलिङ्गे अपि प्रयोगः भवति, नित्यम् एकवचने एव रूपाणि भवन्ति इति सर्वम् आदौ उक्त्वा तदनन्तरम् अस्मिन् पाठे
केषाञ्चन संख्यावाचकशब्दानां विग्रहः कथं लेखनीयः तदुक्तमस्ति. So he has selected a specific small sankhya words and he has taught us the vigraha, how to write the vigraha for those words. तत्र एकोनविंशतिः 19 एकोनविंशतिः इति अस्ति चेत् एकेन ऊनविंशतिः इति विग्रहः. So all these has to be memorized. This is extremely important for the exam. You will definitely get a question on this. So ekena ऊनविंशतिः इति विग्रहः पूर्वसदृश समोनार्थ. So there is ऊन over here. पूर्वसदृश समोनार्थ कलह निपुण मिश्र लक्षणैः इति अत्र तृतीया तत्पुरुषः समासः. तत्र अन्यः अपि कश्चनः शब्दः विद्यते एकाद्नविंशतिः. दिस इज आल्सो अ सिनोनिम फॉर 19. एकाद्नविंशतिः. सो दिस इज द प्लस न. नो चेत् एकान्नविंशतिः. सो डबल नकार इज देयर. एकाद्नविंशतिः एकान्नविंशतिः उभयोः अर्थः 19 इत्येव, परन्तु शब्दाः भिन्नाः सन्ति. तत्र एकेन न विंशतिः इति विग्रहः. एकेन ऊनविंशतिः इत्यत्र एकोनविंशतिः इति सिद्ध्यति. एकेन न विंशतिः इत्यत्र एकाद्नविंशतिः और एकान्नविंशतिः इति समस्तपदं सिद्ध्यति. तत्र तृतीया तत्कृतार्थेन गुणवचनेन इत्यस्मिन् सूत्रे तृतीया इत्यस्य योगविभागं कृत्वा समासः सिद्ध्यति. प्रक्रियायाम् एकादिश्चैकस्य चादुक् इत्यनेन नए शब्दः प्रकृत्या भवति. सो दिस इज ऑल देयर इन योर बुक, सो इट इज इंपॉर्टेंट. एकेन न विंशतिः. प्लीज अंडरस्टैंड दिस. न इत्यस्य तत्र पृथक् रूपेण समासः न भवति. सामान्य रूपेण अस्माभिः किं दृश्यते? न उत्तमम् अनुत्तमम्, न एक अनेक. सो यू गेट अ नए समास ओवर देयर. तादृशः नए समासः अत्र न भवति. तस्य सूत्रमस्ति एकादिश्चैकस्य चादुक् इति सूत्रेण तत्र न इति प्रकृत्या भवति. आदेशः नो चेत् तस्य समासः न भवति, अपि तु एक इति शब्दस्य आदुक् इति आगमः भवति. सो दिस होल थिंग गेट्स कंबाइंड. यू हैव एक प्लस आदुक् प्लस न प्लस विंशति. सो एक प्लस आदुक् गिव्स एकाद. ककारस्य इत्संज्ञा तस्य लोपः, उकारः उच्चारणार्थः तस्य लोपः. सो आदुक् इत्यत्र आद इति अवशिष्यते. एक प्लस आद गिव्स एकाद. एकाद प्लस न प्लस विंशतिः एकादनविंशतिः और एकान्नविंशतिः. यरो अनुनासिके अनुनासिको वा इति विकल्पेन अनुनासिकः. सो एकादनविंशतिः एकान्नविंशतिः. अनेन प्रकारेण 19 इत्यस्यैव कृते एकोनविंशतिः इति शब्दः, एकादनविंशतिः इति शब्दः, एकान्नविंशतिः इति शब्दः अत्र विग्रहौ अपि दत्तौ स्तः. 19 इति शब्दः अपि तस्मिन्नेव सन्दर्भे. 19 इत्युक्ते 19 इति अपि वदामः. नवाधिकाः 10 इति तत्पुरुषसमासः. नो चेत् नव च दश च अनयोः समाहारः इति तत्र समाहारद्वन्द्वसमासः अपि स्वीक्रियते. एवमेव त्रयोदश इत्यत्रापि त्र्याधिकाः 10 3 + 10 त्र्याधिकाः 10 इति समासः. नो चेत् त्रयश्च दश च इति समाहारः. सो ईदर वे यू कैन डू. नवदश कैन बिकम नवाधिकाः 10 और नव एंड 10, नव च दश च. त्रयोदश विल बिकम त्रि अधिकाः त्र्यधिकाः 10 और त्रयः च दश च. सिमिलरली त्रयोविंशतिः त्र्यधिकाः विंशतिः और त्रयश्च विंशतिश्च. विसर्ग हैज टू बी देयर. त्रयश्च विंशतिश्च. अनेन प्रकारेण अत्र केषाञ्चन शब्दानां समस्तपदस्य नो चेत् तत्र समासस्य विग्रहः लेखनीयः चेत् कथं लेखितुं शक्यते इत्यस्य विषये विवरणं दत्तम् अस्ति. अत्रैव भवतां पुस्तके विद्यमानस्य 46अधिकशततमस्य पाठस्य अध्ययनं समाप्तम्. भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 47अधिकशततमः पाठः. अस्मिन् पाठे
विशिष्टानां संख्यानां कथं निर्देशः करणीयः इत्यस्मिन् विषये कानिचन उदाहरणानि उक्तानि सन्ति. So what he has done is he has taken certain specific numbers and he has taught us how to write these numbers in Sanskrit. तत्र उदाहरणं पश्यामः 1003 people इति लेखनीयं. तर्हि किं करणीयम् इति चेत् त्र्यधिकसहस्रम् इति वक्तुं शक्यते. So everybody knows this, everybody writes it exactly like this, but this is just introduction. Things will get a little bit complicated a little later. So त्र्यधिकसहस्रं, so 3 plus 1000, or you can say त्र्युत्तरसहस्रं, so 3 उत्तरसहस्रम्. अस्माभिः सर्वत्र तादृशमेव क्रियते. अत्रापि 147 इति अस्ति, तस्य संस्कृते कथं लेखनीयम् इति चेत् 47, so that's 47. You can say अधिकं शतम् or you can say उत्तरं शतम्. So 47 or 47 अनेन प्रकारेण अत्र लेखितुं शक्यते. 3000 people इति अस्ति चेत् 3 गुणितं सहस्रम् इति वदामः. 3 multiplied by 1000, 3 गुणितं सहस्रम् इति वदामः. अतः 1003 अस्ति चेत् तत्र अधिक इति शब्दः प्रयुज्यते. त्र्यधिकसहस्रं. 3000 इति अस्ति चेत् गुणित. These are simple mathematical operations. 3 गुणितं सहस्रं जनाः इति उच्यते. कुत्रचित्, and here is where the confusion starts, कुत्रचित् त्रिसहस्रं जनाः इति अपि शब्दः श्रूयते. सो त्रिसहस्रं जनाः इति शब्दः यत्र श्रूयते तत्र 3000 इति अर्थः सामान्यरूपेण भाषायां स्वीक्रियते. तस्य त्रिसहस्रम् इत्यस्य विग्रहः अपि त्रिगुणितं सहस्रम् इत्येव अस्ति. सो त्रिगुणितं सहस्रम् इति व्यस्तः प्रयोगः, त्रिसहस्रम् इति समस्तः प्रयोगः. परन्तु वस्तुतः एतादृशः त्रिसहस्रं जनाः इति समस्तः प्रयोगः प्राचीनग्रन्थेषु नैव दृश्यते इति तत्र लेखे निर्दिष्टम् अस्ति. So my knowledge is limited to whatever is there in your book. I have not actually studied numbers and mathematics in that detail. So तत्र पुस्तके निर्दिष्टम् अस्ति त्रिसहस्रं जनाः एतादृशः विग्रहः प्राचीनग्रन्थेषु नैव दृश्यते. परन्तु इदानीन्तनकाले जनैः त्रिसहस्रम् इति शब्दः प्रयुक्तः अस्ति, शिष्टैः अपि प्रयुक्तः अस्ति. स्थितस्य गतिः चिन्तनीया इति न्यायेन अत्र अयं विग्रहः कृतः. वस्तुतस्तु व्याकरणरूपेण पश्यामश्चेत्, and this is purely from the point of view of व्याकरण, not the usage, only the व्याकरण, त्रिसहस्रम् इत्यस्य विग्रहः त्र्यधिकं सहस्रं नो चेत् त्रिगुणितं सहस्रम् इति उभयथा संभवति. अतः सम्पूर्णरूपेण व्याकरणेन चिन्तनं कुर्मश्चेत् त्रिसहस्रं कैन आल्सो मीन 1003, त्र्यधिकं सहस्रं मध्यमपदलोपि, नो चेत् त्रिगुणितं सहस्रं पुनरेव मध्यमपदलोपि 3000. अतः व्याकरणरूपेण 1003 इति अपि त्रिसहस्रं, 3000 इति अपि त्रिसहस्रम्. एतादृशं कन्फ्यूजन संशयः मा भूत्. अत एव तत्र त्रिगुणितं शतं, त्रि अधिकं शतम् इति विशिष्टः व्यस्तः प्रयोगः करणीयः. शक्यं चेत् त्रिसहस्रम् इति शब्दस्य प्रयोगः मा भूत् इति तत्र पुस्तके लिखितमस्ति. किमर्थं तत्र कन्फ्यूजन संशयः भवितुमर्हति. त्रिसहस्रम् इति वदामश्चेत् 1003 अस्ति उत 3000 अस्ति इति तत्र संशयः भवितुमर्हति. लोकव्यवहारे तादृशः संशयः न भवति. लोकव्यवहारे तु त्रिगुणितं शतं 3000 इत्यस्यैव कृते त्रिसहस्रं शब्दः प्रयुक्तः दृश्यते. परन्तु प्योरली फ्रॉम ग्रामेटिकल पॉइंट ऑफ व्यू देयर माइट बी अ कंफ्यूजन. अतः शक्यं चेत् त्रिगुणितं सहस्रम् इत्येव शब्दः प्रयोक्तव्यः, नो चेत् त्रिसहस्रम् इति शब्दः प्रयुज्यते चेदपि सामान्यरूपेण तस्य त्रिगुणितं सहस्रम् इति अर्थः लोके भवति इति स्मर्तव्यम्. 1003 इत्यस्य कृते त्रिगुणितं सहस्रम् इति शब्दः यद्यपि व्याकरणरूपेण साधु अस्ति तथापि तादृशः न प्रयोक्तव्यः. तादृशः लोकव्यवहारः, लोकव्यवहार इत्युक्ते इदानीन्तनकाले, नाट् प्राचीन, तादृशः अद्य लोकव्यवहारः न दृश्यते. अतः 1003 इत्यस्य कृते त्र्यधिकसहस्रं,
3,000,000 इति विग्रहवाक्यमेव प्रयोक्तव्यम् 3,000 इत्यस्य कृते शक्यं चेत् विग्रहवाक्यं प्रयोक्तव्यं नो चेत् 3,000 इति उच्यते चेदपि तस्य साधुत्वं वक्तुं शक्यते इति अत्र आशयः। इतोपि कानिचन वाक्यानि अत्र अग्रे लेखे उक्तानि सन्ति। All these are actually taught in Bhashapaka 1 also. 2 or 3 people द्वित्राः जनाः इति उच्यते। तत्र संख्यया व्यया सन्ना दूराधिक संख्या संख्येये इति सूत्रेण बहुव्रीहि समासः द्वौ वा त्रयः वा. So these vigraha will be important because all these names dvitraha, trichaturaha, panchashaha, all these names are already taught in Bhashapaka 1. So if they have to test you, they will probably test you based on the vigraha vakya or based on the sutra name or based on the pratyaya. So dvau va trayah va dvitraha iti tatra shabdah siddhyati sankhya vyaya sanna duradhika sankhya sankhyeya iti bahuvrihi samasah तदनन्तरं डच इति प्रत्ययः भवति द्वि प्लस 3 प्लस डच gives द्वित्र 3 or 4 people त्रिचतुराः जनाः त्रयः वा चतुराः वा त्रिचतुराः सूत्रम इज सेम संख्यया व्यया सन्ना दूराधिक संख्या संख्येय इति बहुव्रीहि समासः परन्तु तत्र पूर्वस्मिन् उदाहरणे डच इति प्रत्ययः आसीत् अत्र अस्मिन् उदाहरणे अच् इति प्रत्ययः अस्ति देयर इज अ टाइपिंग मिस्टेक इन your book also gives dacha pratyaya here that is a typing mistake this should be acha pratyaya so achatura vichatura ityasmin sutre it's a very huge sutram अस्मिन् सूत्रे पाठितेन चतुरः अच् प्रकरणे त्रुपाभ्याम् उपसंख्यानम् इति वार्तिकेन अच् इति प्रत्ययः भवति 3 plus chatur plus ach you get 3 chatura 5 or 6 people panchashaha janaha panch va षड् va panchashaha तदेव सूत्रं संख्यया व्यया सन्ना दूराधिक संख्या संख्येये तदनन्तरं डच एव प्रत्ययः यथा पूर्वमपि बहुव्रीहौ संख्यये डज बहुगणनात् अत्रापि बहुव्रीहौ संख्यये डज बहुगणनात् इति डच प्रत्ययः पंचन प्लस शश प्लस डच गिव्स पंचश अतः किं स्मर्तव्यम् अत्र त्रिचतुराः इत्यत्र अच् प्रत्ययः अस्ति those who know a little bit of grammar I can explain why dutch pratyay cannot be there if dutch pratyay comes प्रत्यय से डित्वा तत्र टिलोपः संभवति so 3 plus chatur the tilopa ur will go away and only trichat will remain your final form is not trichat your final form is trichatura so we cannot have a dacha pratyaya so thankfully vartikakara understood this and he gave an acha pratyaya over there so 3 plus chatura plus acha gives 3 chatura अतः द्वित्रा इत्यत्र तु टिलोपे कृते एव रूपं सिद्ध्यति सो 3 इत्यस्य टिलोपे कृते द्वि प्लस 3 प्लस अ द्वित्र एवमेव पंचन प्लस ष इत्यत्र टिलोपे कृते पंचन प्लस ष सो अश विल गो अवे एज टी सम्यक सो पंचन प्लस ष पंचन इत्यस्य नलोपः प्रातिपदिकान्तस्य इति नकारस्य लोपः पंच प्लस ष प्लस अ पंचश इति तत्र रूपं सिद्ध्यति अनेन प्रकारेण द्वित्राः त्रिचतुराः पञ्चशाः इत्येतेषां सिद्धिः कथं भवति तद् अत्र सूत्ररूपेण निर्दिष्टम् अस्ति the last word sentence that we want to talk about is 3,000 or 4,000 people. So there were many people over there, around 3,000 to 4,000 people were there. तादृशं वक्तव्यमस्ति चेत् किं वक्तव्यं जनानां त्रिचतुराणि सहस्राणि. So trichatura word was derived on the previous slide. Trichatura, 3 or 4. So you say 3 or 4,000. So jananam त्रिचतुराणि सहस्राणि सो दिस इज द संख्यान भाषापाकः प्रथमः इत्यत्र संख्येय संख्यान इत्येतयोर्मध्ये भेदः पाठितः आसीत् सो अत्र संख्याने प्योरली न्यूमेरिक क्वांटिटी अस्मिन् संदर्भे अत्र प्रयोगः क्रियते अतः त्रिषु वचनेषु प्रयोगः संभवति सहस्रं सहस्रे सहस्राणि जनानाम् एकं सहस्रं जनानां द्वे सहस्रे जनानां त्रीणि सहस्राणि I think people are more familiar with this Vimshati because that is quoted as a typical example. Jananam Vimshatihi, Jananam Vimshati, Jananam Vimshatayah. In the same way, Jananam Sahasram, Jananam Sahasre, Jananam Sahasrani. तदेव प्रकारेण अत्र जनानां त्रिचतुराणि सहस्राणि इति वक्तुं शक्यते
You cannot make a samasa over here. Understand this. I'm going to talk about it, but warning, you cannot say jananam tri chatura sahasrani. That is not acceptable. Jananam tri chaturani sahasrani tadeva vaktavyam. Other option, you can say jananam tri chatura sahasri. So very peculiar word. Jananam tri chatura sahasri iti vaktum shakyate. Just like the way ashtanam adhyayanam samaharaha ashtadhyayi. In the same way, tri chaturanam sahasranam samaharaha tri chatura sahasri samahara dvandvaha. अतः जनानां त्रिचतुर सहस्री इति वक्तुं शक्यते. नो चेत् separate it out. Trisahasram janaha chatusahasram va janaha. So verbatim translation. What is 3000? Trisahasram or Trigunitam sahasram. What is 4000? Chatusahasram. So Trisahasram chatusahasram va janaha. So separate it out. Trisahasram chatusahasram va janaha. Trigunitam sahasram trisahasram. Chaturgunitam sahasram chatusahasram. अनेन प्रकारेण अत्र त्रयः पर्यायाः सन्ति. All these are valid ways. You can use any of them. Jananam tri chaturani sahasrani iti vaktum shakyate. Jananam tri chatura sahasri iti vaktum shakyate. Tri sahasram chatusahasram va janaha iti api vaktum shakyate. अन्ते कः विशेषः? तत्र मया यथा पूर्वमुक्तं त्रिचतुर तथा सहस्र इत्येतयोः मध्ये कर्मधारय समासः न संभवति. And this is very important because this is something that almost everybody makes mistakes while talking. संख्यावाचकः शब्दः कर्मधारय समासे भागम न गृह्णाति. So you cannot simply say panchapatanam. So maya panchanam pathanam adhyanam krutam is correct. But you cannot combine the panchanam and pathanam to say panchapathanam. So panchapathanam adhyanam krutam. Dashajanaihi adhyanam krutam is not correct. Dashabhihi janaihi adhyanam krutam iti vaktavyam. So tatra दिक्संख्ये संज्ञायाम इति विशिष्टेन सूत्रेण सामान्य रूपेण संख्यावाचकस्य शब्दस्य कर्मधारय समासः प्रतिषिध्यते. Only specific examples over there are present, like saptarshihi, saptaha rishayah, saptarshihi, or pancham raha. So various specific examples are over there. Barring those particular examples, दिक्संख्ये संज्ञायाम इत्यनेन अन्येषां कृते तत्पुरुष समासः समानाधिकरणः तत्पुरुष समासः इत्युक्ते कर्मधारय समासः प्रतिषिध्यते. सो ही एक्सप्लिसिटली सेज केवलं संज्ञायाः विषये. If it is not a samnya, you cannot combine pancha and brahmanaha to say pancha brahmanaha. You have to keep these two words separate, pancha and brahmanaha. Ataha atra त्रिचतुर तथा सहस्रम एतयोर मध्ये कर्मधारय समासः न भवति. अत्र दिक्संख्ये संज्ञायाम इत्यनेन तस्य नियमनं भवति. केवलं विशिष्टेषु एव उदाहरणेषु एतादृशः कर्मधारय समासः संभवति. त्रिचतुराणि सहस्राणि इत्यत्र न संभवति. अनेन प्रकारेण अस्मिन् पाठे विशिष्टानां वाक्यानां संस्कृते कथं परिवर्तनं करणीयम् इत्यस्मिन् विषये उदाहरणानि उक्तानि वर्तन्ते. अत्रैव भवतां पुस्तके विद्यमानस्य सप्तचत्वारिंशदधिकशततमस्य सप्तचत्वारिंशदुत्तरशततमस्य वा पाठस्य अध्ययनं समाप्तं. किञ्च अत्र संख्याः इत्यस्य प्रकरणस्य अपि अध्ययनं समाप्तम्.